एव तस्य पुरुषविदताम् अन्वयः पुरुषविदः तस्य यजुरेव धियः दक्षिणपक्षः स्तवोत्तरपक्षः आदेश आत्मा अधर्वाङ्गिरसपुत्रप्रदिष्टा तदप्येषस्तोको भवति यतो वाचो निवर्तन्ते अप्राप्यमनुशासः आनन्दब्रह्मणो विद्वान् न विवेदि कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य असात्मा येनस्मात् मनोमयात् अज्ञोऽन्तरात्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य शक्तैव शिरः कृतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महापुरुषं प्रतिष्ठा तदप्येषस्तोको भवति विज्ञानं यज्ञं तनुते सर्वाणि तनुते विष विज्ञानं देवा सर्वे ब्रह्मजे ब्रह्मात्मजे ज्ञानं ब्रह्मजे श्वेता तस्मादे समाजति शरीरे आत्मनो हित्वा सर्वान् कामान् समश्नुतैति तस्यैष एव शारीर आत्मा यत्पूर्वस्य सर्वात्मा एतस्मात् विज्ञानमयात् अज्ञोत्तरात्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्रियमेव श्रियः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्ममुच्चप्रतिष्ठा तदप्येषस्तोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सत्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अनादो न प्रश्नः उदा विद्वानं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानं लोकं प्रेत्य कश्चित् समस्तुतः सोदामयत भवस्य प्रजायेते सतपोलभ्यत सतपस्तत्त्वा इदं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चद्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च अमृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचरे तदप्येषस्तोको भवति असत्त्वादितमग्रमासीत् ततो वै सतजायत तदात्मानं स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतः न सोऽपि सः न सत्कृत्येवायं तत्त्वानपि भवति यदेश आकाश आनन्दो न स्यात् येष
वयं विदुषो मन्वानस्य तदप्येतश्लोको भवति ईशानापादपदे ईशो वेति सूर्यः ईशानापादस्य मृत्योर्तावति पञ्चमयिति चैतानन्दस्य भीमागस्य भवति युवास्यासादियुवाचार्यतः आविष्टो सुविष्टो बलिष्ठः तस्येयं पृथिवी सर्वव्युत्तस्य पूर्णस्य दैवो मानुष आनन्दः ते ये सदं मानुष आनन्दः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं मनुष्यगन्धर्वाणामानन्दः स एको एव गन्धर्वाणामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं देवगन्धर्वाणामानन्दः स एव चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं विदृढाचिरलोकलोकानामानन्दः स एव जानजानां देवानामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदमाजानजानां देवानामानन्दः स एव कर्मदेवानां देवानामानन्दः ये कर्मणा देवानभियन्ति श्रोत्रियस्य चाकामहतस्य ते ये सदं कर्मदेवानां देवानामानन्दः स एको देवानामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं देवानामानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदमिन्द्रस्यानन्दः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं बृहस्पतेरानन्दः स एकं जातवेरानन्दः श्रोत्रियस्य चाकामहतस्य ते ये सदं प्रजापतेरानन्दः स एको ब्रह्मणः आनन्दः श्रोत्रियस्य चाकामहतस्य स यस्यायं पुरुषे यस्यासावादित्ये स एवंवित् अस्माल्लोकान् वेद्य एतमन्नमयमात्मानमुपसङ्क्रामति एतप्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येतश्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न विवेदि कुतस्तनेति एतरुं भवति किमहं साधुनागरम् किमहं पापमकरमिति स एवं विद्वान् एते आत्मानग्रसुते मुखे वैचयेते आत्मानग्रसुते य एवं वेद इत्यमविषते बृहर्वैवारुणिः वरुणपितरमुपससार अलीहि भगवो ब्रह्मेति तस्मायेतत्प्रोवाच अन्नं प्रारब्धचक्षुश्रो ब्रह्मणो वाचमिति तदुक्तोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि
जीवन्ति यद्वयव्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतमस्तत्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव कल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नप्रयभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेयिवो ब्रह्मेति ब्रह्मोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतमस्तत्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणादेव कल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयव्यभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेयिवो ब्रह्मेति तपोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतमस्तत्त्वा मनो ब्रह्मेति व्यजानात् मनसो देव कल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनःप्रयव्यभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेयिवो ब्रह्मेति तपोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतमस्तत्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानादेव कल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयव्यभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेयिवो ब्रह्मेति तपोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतमस्तत्त्वा अस्माकं सम्पदो मयाम् मम कलगते कालिन्दे कालिगारी कलयगो बुड कालिमा कैडबारे तम्मे कृतस्तत्त्वदैवं वेदमूलप्रमाणात् एतच्चाणात् तच्चादनभवति भवात् कोक्तसाक्षी तुते स्यात् अन्धस्तत्त्वमहनेन्द्रहरये मृग्य मन्यस्तवत्तो मनसा ब्रह्मणा दृष्टे विमाने वरदग्रजः प्ररादे मृदुदीर्घाक्षः चित्रजे दशिनं यथा तं वैश्रवणसङ्कातं स्वविष्टं स्वलङ्कृतं तदर्शतु तपर्यङ्के सौवर्णे सोत्तरच्यते अगागरुतिरारूपे शुचितेन सुगन्धिनाः अनिरुक्तम्बराहतेन सन्दनेन परन्तमो सितजा बाष्पदब्गामे पालज्वलनहस्तजा उपेतं जितजा पूजा चित्रजा सजिनं जदा तं पवद्विवाहन्तं उपमन्नं स्वदेस्तदा पवन्ते वरदं मन्दी विनयज्ञा विनीतवते सानानादराङ्गानि वस्त्राण्याभरणानि च सन्तनानि च दिव्यानि माल्यानि विविधानि च अलङ्कारवितस्तेवाः नार्यपद्मनिवेक्षणाः
उपस्थितात्मं विधिवत् स्नापयित्यन्तिरागव तत्सर्वं प्रतिगृह्णे स्व भक्तानुग्रहकाम्यया येनाजातिलपङ्कसम्पगमिण तत्कोलमुत्तीरकाश्मीरवद् सानीयं तमनीयतीर्थविदात्तं गुरो सानाद्रीशेषगदान्ध्र पायप्रतापत्रयाद् कौशिकङ्गेल्वियैकात् अलिक्य ஓடிவந்தவேற்பையாரவா ஊர் சிலையாய் தாடகரை கொன்று வந்து கரகாரவா மன்னவர்கள் மனம் மருக மன்மகளை மனம் புரிய விண்ணவர்கள் விரும்பி நிற்க எல்லோரோன் முன்வரித்தாய் விடாத்தேரவா ரஜோனிவன் மரத்தண்டதரம் தீரவா நாடகமெல்லாம் திரிந்த உள்கரிய திருமேனி பாட்டம் தீர்வா ஆர்மகளை விருந்து உலகம் பறிக்கின்ற பந்ததீரவா ஜபரே உமகளும் பார்மகளும் வந்து போகமஜக்காரவா மாயமதுகைதவரை மத்திட்ட மஜக்காரவா ஜபரே திருமஞ்சனம் கண்டருளி கோலம் செய்து இங்கே இருந்து அடியோமோடும் நின்றாலும் விரிவிட்டு ஆயிரம் பல்லாண்டு பண்பறைய வானகமுய்ய அமரருய்ய மண்முய்ய மண்ணுடையில் மனிதருய்ய துன்பமல்லா சுகம் மயர மயர் ஒன்றில்லா சுகம் மலர அகமகிடும் தொண்டர்வாழ வாழ்ந்திடுக வாழ்ந்திடுகவே சோனாதத தவகிரீட மனப்பிரபாதிகி மந்தாகினி பவதி மங்களமந்தகாசையே ஆத்ராம் விழாவி முனனை முனஜாத தேதே தீர்த்தத்ரயம் பிரகடயதி அபிஷேகவாரியே ஜெயிவிதயீ பவ அருளப்பாடு சங்கதாரா பத்மதாரா புருஷசூத்தமட்டர் மங்களவாத்யமா சஹஸ்ரதீரா ஷண்ணோ நித்தர சம்மருணா ஷண்ணோ வர்த்தயமா ஷண்ண இந்திரோ ப்ரஹஸ்பதி ஷண்ணோ விஷ்ணுருக்ரமः நமோ பிரம்மணே நமஸ்தே வாயோ त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शीक्षां व्याख्यास्यामः वर्णस्वरः उपनिषदं महिलोकमदिज्योतिषमदिविद्यमदि प्रचमध्यात्मा विद्या सच्चते अनादिलोका पूर्वरूपा आदित्य उत्तर रूपा
दीयते प्रजया जगन्नसा वृषभो विश्वरूपः कमेन्द्रो वेदया स्फुरोता हरिहत्मे विचर्चन कर्णाभ्यामो हि विश्रवान् कृतं मे गोपाय सर्वानाकेयवात्मनः अन्नपाने च सर्वदा योमसां वचवेक्षण स्वाहा यशोदनेता विस्वाहा आदित्येन वाव सर्वे लोका महीयन्ते इति वायुवो इति चन्द्रमा इति मारुतः सोमरिति यजोगंसि ब्रह्मणा वाव सर्वे वेदामहीयन्ते भुवयित्यपादः आदयित्यन्नः भावयेता सदस्यस्तरुत्ताः आयो वेदा सर्वे तैदेवा परिभावन्ति तस्मिन् तयः पुरुषो मनोमयः अन्तरेव पादुके आपवोषधयो वनस्पतय आकाश आत्मा अराध्यात्मा कष्टो ब्रह्मणो वाग् एतदभिधाय ऋषिरवोचते वाग्देनैव पाण्डस्पृणोतीति वो विदितगौ सर्वो
प्रतिगृह्णाति ओमित्यग्निहोत्रमनुजानाति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने स्वाध्याय प्रवचने नमश्च स्वाध्याय प्रवचने अन्यश्च स्वाध्याय प्रवचने हरितयश्च स्वाध्याय प्रवचने प्रजात स्वाध्याय प्रवचने प्रजादित्य स्वाध्याय प्रवचने तमोनित्यतो वृत्तिः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यवद्यानि कर्माणि तानि सेवितव्यानि नोयितराणि यान्यस्माकं सुचरितानि तानि प्रोपास्यानि नोयितराणि
सुगाय परमे व्योमन्ये सोऽसुते सर्वान् कामान् ब्रह्मणा विभस्तिते धिये तस्मात् वा एतस्मादात्मन आकाशसम्भूतः आकाशात् वायुः वायोरग्निः अग्निरापः अद्य पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषो नरसमयः तस्येदमेव श्रियः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इयम् उच्चं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश पृथिवी गोषिता अनो अन्नेनैव जीवन्ति अनैरतव्यञ्जन्ततः अन्नकुलीभूतानाद्येष्टः तस्मात् सर्वौषधमुच्यते सर्वं वै येनमाप्नुवन्ति येन ब्रह्मोपासते अन्नकुलीभूतानाद्येष्टः तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातार्यण्येन वर्तन्ते अद्य देवि च भूतानि तस्मादन्नं तदुच्यत इति तस्मात् त्वा एतस्मादन्नरसमयात् अन्योदरस्रभात् सभूमिं विश्वतो वृत्वा अद्यनिष्कन्दशाकुला मनुष्ये वेदनं सर्वं यद्बोधयच्च भव्यः उदामृतत्वस्येषानः यदन्नेनादिवो हरि एतावानस्य महिमा अलोकयास्य पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्तमुलै पुरुषः आदोऽस्येनापमात्मनः ततो विश्वं व्यक्रामते शासनानसने अपि तस्मात् विराट जायत विराटो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाद्य ग्रीष्मयित्वत्सरत्तविः सप्तास्यासन् परितयः त्रिसप्तसमिरकृताः देवायं यज्ञं दत्वानाः अवद्धं पुरुषं वसो तैर्यज्ञं बर्हिषि प्रोक्षन्ने पुरुषं जातमत्कृतः तेन देवाय शब्दः साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः समृतं पृषदाच्च पदो गच्छामचक्रे वायव्याने आयज्ञाग्राम्याशये तस्मात् यज्ञात् सर्वभूतः ऋषः सावानिजन्तिरे चन्द्रागुंसिजन्तिरे तस्मात् यदुस्तस्मादजायत तस्मादस्मादायन्त
विदधद्रूपमेति तत्पुरुषस्य विश्वभाजानवत्ते वेदाहमेनं पुरुषं पदान्तम् आदित्यवर्णं तमसस्परस्ताय त्वमेवं विद्वानमुजैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां